ഓം നമോ ഭഗവത വാസുദേവ നാരായണീയം ദശകം നാൽപ്പത്തി നാല് ശ്രീകൃഷ്ണനാമകരണം ഗൂഢം വസുദേവിരാകർ തേ നിഷ്ക സംസ്കാരാൻ ഹൃദ്ഗതഹോരാ തോർഗമുനിസ്ത് ഗൃഹം വിഭോ ഗതാവാൻ नन्दोऽथ नन्दितात्मा वृन्दिष्ठं मानयन्नमुं यमिनां मन्दस्मितार्द्रमुचे त्वत्संस्कारान् विधातुमुत्सुकधी यदुवंशाचार्यत्वात् सुनिभृतमिद कथयन् गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्दनाम्नो वा इति नूनं चक्रे तव नाम, नाम, नाम रामरहसि विभो कृषिधातुणकाराभ्यां सत्तानन्दात्मदां किलाभिलपत् जगदखकर्षित्वं वा कथयदृशि कृष्णनामते व्यतनोत् अन्यांश्च नामभेदान्व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं पित्रे स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकै पुनः शोकै दृह्यति यः स तु ने नश्येत् इत्यवदत्ते महत्त्वमृषिवर्य जेष्यति बहुतरदैत्याेष्यति निजबन्धुलोकमलपदं श्रोष्यसि सुविमलकीर्ति अस्येति भवद्युभूतिमृषिरुचे अमुनैव सर्वदुर्गं तरितास्थकृतास्थमत्र तिष्ठत्वं हरिरेवेत्यनभिलपनित्यादित्वामवर्णयत्